त्यागं सदा अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः श्रवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः। क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः। एतत् षोडश नामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे दुर्जये च तथैव च। कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम्। आयुरारोग्यवश्यश्च धनधान्यसुखावहम्। अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः श्रवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः। क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः। एतत् षोडश नामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे दुर्जये च तथैव च। कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम्। आयुरारोग्यवश्यश्च धनधान्यसुखावहम्। अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च। अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः श्रवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च।
त्रयोदशो ब्रह्मचारी षाण्मातुर चतुर्थशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडश नामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः श्रवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुर चतुर्थशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम् अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमो विद्यात् षष्ठः श्रवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुर चतुर्थशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम्
आयुरारोग्यवस्यश्च धनधान्यसुखावहम्। अभीत्सितार्थ सिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः श्रवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः। क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः। एतत् षोडश नामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे दुर्जये च तथैव च। कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम्। आयुरारोग्यवस्यश्च धनधान्यसुखावहम्। अभीत्सितार्थ सिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च। अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः श्रवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः। क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः। एतत् षोडश नामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे दुर्जये च तथैव च। कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम्। आयुरारोग्यवस्यश्च धनधान्यसुखावहम्। अभीत्सितार्थ सिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्।
प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्दयेव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः गांगेयः पञ्चमो वित्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडश नामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवश्यश्च धनधान्यसुखावहम् अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः गांगेयः पञ्चमो वित्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडश नामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवश्यश्च धनधान्यसुखावहम् अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः गांगेयः पञ्चमो वित्यात् षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः
षोडशशिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरं विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभते कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवश्यश्च धनधान्यसुखावहम् अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमो वित्यात् षष्ठः श्रवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरं विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभते कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवश्यश्च धनधान्यसुखावहम् अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमो वित्यात् षष्ठः श्रवणोद्भवः सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः एकादशः शक्तिधरो गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडशनामानि जपेत् सम्यक् सदादरं विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभते कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवश्यश्च धनधान्यसुखावहम्
जगं सदा अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः शरवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः। क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः। एतत् षोडश नामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे दुर्जये च तथैव च। कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम्। आयुरारोग्यवश्यश्च धनधान्यसुखावहम्। अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः शरवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च। त्रयोदशो ब्रह्मचारी षाण्मातुरचतुर्दशः। क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः। एतत् षोडश नामानि जपेत् सम्यक् सदादरम्। विवाहे दुर्गमे मार्गे दुर्जये च तथैव च। कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत्। कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम्। पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम्। आयुरारोग्यवश्यश्च धनधान्यसुखावहम्। अभीत्सितार्थसिद्ध्यर्थं प्रवक्ष्ये नाम षोडशम्। प्रथमो ज्ञानशक्त्यात्मा द्वितीयो स्कन्द एव च अग्निभूश्च तृतीयस्यात् बाहुलेयश्चतुर्थकः। गांगेयः पञ्चमो वित्यात् षष्ठः शरवणोद्भवः। सप्तमः कार्तिकेयः स्यात् कुमारस्यादधाष्टकः। नवमः षण्मुखश्चैव दशमः कुक्कुटध्वजः। एकादशः शक्तिधरो गुहो द्वादश एव च।
त्रयोदशो ब्रह्मचारी षाण्मातुर चतुर्दशः क्रौञ्चभित् पञ्चदशकः षोडशः शिखिवाहनः एतत् षोडश नामानि जपेत् सम्यक् सदादरम् विवाहे दुर्गमे मार्गे दुर्जये च तथैव च कवित्वे च महाशस्त्रे विज्ञानार्थी फलं लभेत् कन्यार्थी लभतेत् कन्या जयार्थी लभते जयम् पुत्रार्थी पुत्रलाभश्च धनार्थी लभते धनम् आयुरारोग्यवस्यश्च धनधान्यसुखावहम्।